सुन्दरकाण्डम् अष्टपञ्चाशत्सर्गः 20 श्लोकम्। शरीरेण महाशैलक शैलेन च महादतौ उत्तमं जवमास्ताय शेषं बन्धनमास्थितः ततोकं शुचिरं कालं वेकेन अभ्यकमम्बति ततः पश्याम्यहं देवीं सुरसां नागमादरं समुद्रमध्ये सा देवी वचनं माम् अभाषत मम पक्षप्रतिष्ठस्त्वम् अमरैर्करिसत्तम अधस्त्वां पक्षयिष्यामि विगतस्त्वं शिरस्य मे एवमुक्तसुरसया प्राञ्जलिः प्रणतस्थितः विवर्णवदनो बुद्ध्वा वाक्यं चेतम्बुदीरयन् रामो दाशरथी श्रीमान् प्रविष्टो दण्डकावनं लक्ष्मणेन सगभ्रात्रा सीतया च परन्तपः तस्य सीता कृता भार्या रावणेन दुरात्मना तस्या सकाशं दुदोहं कमिष्ये रामशासनात् कर्तुमर्हसि रामस्य साहाय्यं विषये सति अथवा मैथिलीं दृष्ट्वा रामं चाक्लिष्टकारिणम् आगमिष्यामि ते वक्त्रं सत्यं प्रति शृणोमि ते एवमुक्ता मया साधु सुरसा कामरूपिणी अब्रवीनादिवर्तेत कच्चिदेष वरो मम एवमुक्तसुरसया दशयोजनमायतः ततोर्धगुणविस्तारो बभूवाकं क्षणेन तु मत्प्रमाणादिकं चैव व्याधितां तु मुखं दया तद्दृष्ट्वा व्याधितं चास्यं ह्रस्वं ह्यकरवं बभुः तस्मिन् मुहूर्ते च पुनः बभूवाङ्कुष्ठमात्रकः अभिपद्यासु तद्वक्त्रं निर्गतोऽहं तत्क्षणात् अब्रवीत् सुरसा देवी स्वेन रूपेण मां पुनः अर्थसिद्ध्यै हरिश्रेष्ठ कच्च सौम्याय दासुकं समायानय च वैदेहीं राघवेन महात्मना सुखी भव महाभागो प्रीतास्मि तव वानर ततोऽहं साधु साध्वीति सर्वभूतैः प्रशंसितः ततो अन्तरिक्षं विपुलं प्लूतोऽहं गरुडे यथा छाया मे निगृहीता च न च पश्यामि किञ्चन सोऽहं विगतवेगस्तु दिशो दश विलोकयन् न किञ्चिदत्र पश्यामि येन मे अपकृता गतिः ततो मे बुद्धिरुद्बन्ना किं नाम कमने मम ईदृशो विघ्नमुद्बन्नो रूपं यत्र न दृश्यते अधोभागेन मे दृष्टिके शोचतापादिता मया ततो अन्ध्राक्षमहं भीमां राक्षसीं सलिलेशयां मृगस्य च महानादं दुग्धोऽहं भीमयादया अवस्थितमसम्भ्रान्तं इदं भाग्यम् अशोभनं वासीकन्दा महाकाय क्षुतिदायामभीप्सितः पक्षप्रणीय मे देहं शिरम् आहारवर्जितं पाडमिद्येव दां वाणिं प्रत्यगृह्णम् अहं दतः आश प्रमाणदधिकं तस्यागायम् अभूरयम् तस्या चास्यं महद्भीमं वर्तते मम भक्षणे न च मां साधु भुपते मम वा निकृतं कृतं ततोऽहं विपुलं रूपं संक्षिप्य निमिषान्तरात्